सम्प्रतः प्रखदाज्जन्मः पशुस्राचकरे वार्या नारायणाग्रामजे तस्माद्वाचा सर्वभूतानि च समानि जञ्जीरे सन्दाशुदं जञ्जीरे तस्मात् अजायतः जे चोभयातः नावोह जञ्जीरे तस्मात् अजावयः तं ब्रह्मेण वरुणं प्रोक्षं पुरखं घातमृतं तेन देवा अवगन्तं सञ्जारुखचेय ततपुरखं भवदेव कथिता वयं कल्पयन्नः मुखं किं सियासितं किं बाहो किं हरे पादे उचेतः ब्राह्मणोऽसि मुखमासित बाहो राजन् घटः पुरोकशौदशं प्रज्ञां शोधा अजायतः चन्द्रमा मनसो जाचक्षोः सूर्यो अजायतः श्रोत्रा प्राणश्च मुखार्बधीरजायतः नाभ्या आसिदन्तर्ष्णवं श्रीष्णोद्योः समपर्वतः पद्म्यां भूमिर्दिश श्रोता तथा लोकान् अकल्पयन्नः ततपुरखेण हविका देवा वसन्तोषादासं ग्रीष्म विदशतभिः सप्ताशं परिदवस्तं सप्त समितगताः देवार्भुजं त्वाना अबन्धं पुरखं पशुनं तं धनेन जन्ममयदन्त देवासानि धर्माणि प्रथमन्यासं तेन नाकं महिमानं सचक्रचक्रपुरवे साध्याः सन्ति देवाः ॐ अदभ्या सम्प्रतः पृथ्वे रसा च विश्वकर्मणे समवृतराजे ब्रह्मोष्ठ विदति भूतिर्वेदादिं वेदोऽहमेतपुरकं महान्तमादित्यं वरण पुरस्सातं महा समेव विदित्याते मृत्युमेने नान्याः पन्था विगते जनाय प्रजापतिचरिते भरते अन्तर्जायमानो बहुधा विजायते तस्य जोनि परिपशन्तु दूरास्मि तस्य ब्रुवाणि विश्वाः जो देव्यो आतपति जो देवानां पुरोहितः पुरो जो देव्यो जातो नमो रोजाय भ्राये जनयन्तो देवा अग्रे कदा दिवन्नः शिष्यते लक्ष्मी पत्न्या वहो रात्र